ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डम् अष्टाविंशः सर्गः। कररामसंप्रहारः। निहतं दूषणं दृष्ट्वा रनेत्रिशिरसा सह करस्याप्यभवत्रासः दृष्ट्वा रामस्य विक्रमम् सदृष्ट्वा राक्षसं सैन्यम् अविशह्यं महाबलः हतं एकेन रामेण त्रिशिरो दूषणावपि तद्बलं हतभूयिष्ठं विमना प्रेक्ष्य राक्षसः आससाद करो रामं नमुचिर्वासवं यथा विकृष्य बलवच्चापं नाराचान् रक्तभोजनान् करक्षिक्षेप रामाय क्रुद्धानाशीविषानिव जाम्बिदून्वन् सुबहुशः शिक्षयास्त्राणि दर्शयन् चचार समरे मार्गान् शरैरतगतः करः ससर्वाच दिशो बाणैः प्रदिशच्च महारथः पूरयामास तं दृष्ट्वा रामोऽपि सुमहद्धनुः ससायकैर्दुर्विषहैः सस्फुलिङ्गैरिवाग्निभिः नभच्चकाराविवरं पर्जन्य इव वृष्टिभिः तद्बभूवशितैर्बाणैः कररामविसर्जितैः पर्याकाशमनाकाशं सर्वतः शरसङ्कुलं शरजालावृतः सूर्यः न तदा स्म प्रकाशते अन्योन्यवदसंरम्भाद् उभयो सम्प्रयुध्यतोः ततो नाळीकनाराचैः दिष्णाग्रैश्च विकर्णिभिः आजगान करो रामं स्तोत्रैरिव महाद्विपं तं रतस्तं धनुष्पाणिं राक्षसं पर्यवस्थितं तदृशुः सर्वभूतानि पाशहस्तमिवान्तकं हन्तारं सर्वसैन्यस्य पौरुषे पर्यवस्थितं परिश्रान्तं महासत्वं मेने रामं करस्तदा तं सिंहमिव विक्रान्तं सिंहविक्रान्तगामिनं दृष्ट्वा नोद्विजते रामः सिंहक्षुद्रमृगं यतां ततः सूर्यनिकाशेन रथेन महता करः आससादरणे रामं पदङ्ग इव पावकं ततोऽस्य सशरं चापं मुष्टिते महात्मनः करचिच्छेद रामस्य दर्शयन् पाणिलाघवम् सपुनस्त्वपरान् सप्त शरानादाय वर्मणि निजगान करक्रुद्धः शक्राशनिसमप्रभान् ततस्तत्प्रहतं बाणैः करमुक्तैः सुपर्वभिः पपाद कवचं भूमं रामस्यादित्यवर्चसः ततः शरसहस्रेण राममप्रतिमौजसम् अर्दयित्वा महानादं ननाद समरे करः सशरैरर्पितक्रुद्धः सर्वगात्रेषु राघवः रराज समरो रामः विधूमोऽग्निरिवज्वलन् ततो गम्भीरनिर्ह्रादं रामशत्रुनिबर्हणः चकारान्ताय सरिपोगो सज्जमन्यन्महद्धनुः सुमहद्वैष्णवं यत्तद् अधिसृष्टं महर्षिणा वरं तद्धनुरुद्यम्य करं समपिधावत ततः कनकपुङ्कैस्तु शरैः सन्नतपर्वभिः बिभेद रामसङ्क्रुद्धः करस्य समरे ध्वजं सदर्शनीयो बहुता विकीर्णः काञ्चनध्वजः जगामधरणीं सूर्यः देवतानामिवाज्ञयां
तं चतुर्भिः करकृद्धः रामं गात्रेषु मार्गणैः विव्याधयुधिमर्मज्ञः मादङ्गमिव तोमरैः स रामो बहुभिर्बाणैः करकार्मुकनिःसृतैः विद्धो रुधिरसिक्ताङ्गः बभूव ऋषितो भृशं सदनुर्दन्विनां श्रेष्ठः प्रगृह्य परमाहवे मुमोच परमेश्वासः षट्शरानभिलक्षितान् शिरस्येकेन बाणेन द्वाभ्यां बाह्वोरतार्दयं त्रिभिश्चन्द्रार्धवक्त्रै च वक्षस्य बिजगानः ततः पश्चान्महातेजाः नाराचान् भास्करोपमान् जिगांसु राक्षसं क्रुद्धः त्रयोदश समाददे ततोऽस्य युगमेकेन चतुर्भिश्चतुरोहयान् षष्ठेन तु शिरःसङ्ख्ये करस्य रथसारथेः त्रिभिस्त्रिवेणुं बलवान् द्वाभ्यामक्षं महाबलः द्वादशेन तु बाणेन करस्य सशरं धनुः छित्त्वा वज्रनिकाशेन राघवः प्रहसन्निव त्रयोदशेनेन्द्रसमः बिभेद समरे करम् प्रभग्नदन्वा विरतः हताश्वो हतसारथिः गदापाणिरवप्लुत्य तस्थौ भूमौ करस्तदां तत्कर्म रामस्य महारथस्य समेत्य देवाच महर्षयश्च अपूजयन् प्राञ्जलयः प्रहृष्टाः तदा विमानाग्रगता समेताः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे कररामसम्प्रहारो नाम 28 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।